श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 91तमः सर्गः। स हताश्वो महातेजाः भूमौ तिष्ठन्निशाचरः इन्द्रजित् परमक्रुद्धः सम्प्रज्वालतेजसा। तौ धन्विनौ जिघांसन्तौ अन्योन्यम् इषुभिः भृशम् विजयेनाभिनिष्क्रान्तौ वने गजवृषाविव। निबर्हयन्तश्चान्योन्यम् ते राक्षसवनौकसः भर्तारम् न जहुर्युद्धे सम्पतन्तस्ततस्ततः। ततस्तान् राक्षसान् सर्वान् हर्षयन् रावणात्मजः स्तुवानो हर्षमाणश्च इदं वचनमब्रवीत्। तमसा बहुलेनेमाः संसक्ताः सर्वतो दिशः नेह विज्ञायते स्वो वा परो वा राक्षसोत्तमाः। धृष्टं भवन्तो युध्यन्तु हरीणां मोहनाय वै अहन्तु रथमास्थाय आगमिष्यामि संयुगम्। तथा भवन्तः कुर्वन्तु यथेमे काननौकसः न युध्येयुः दुरात्मानः प्रविष्टे नगरं मयि। इत्युक्त्वा रावणसुतः वञ्चयित्वा वनौकसः प्रविवेश पुरीं लङ्कां रथहेतोरमित्रः। स रथं भूषयित्वा तु रुचिरं हेमभूषितं प्रासासिशरसम्पूर्णं युक्तं परमवाजिभिः। अधिष्ठितं हयग्नेन सूतेनाप्तोपदेशिना आरुरोह महातेजाः रावणिः समितिञ्जयः। स राक्षसगणैर्मुख्यैः वृतो मन्दोदरीसुतः निर्ययौ नगरात् तूर्णं कृतान्तबलचोदितः। सोऽभिनिष्क्रम्य नगरात् इन्द्रजित् परवीरः अभ्ययाज्जवनैरश्वैः लक्ष्मणं सविभीषणम्। ततो रथस्थम् आलोक्य सौमित्री रावणात्मजम् वानराश्च महावीर्याः राक्षसश्च विभीषणः विस्मयं परमं जग्मुः लाघवात् तस्य धीमतः। रावणिश्चापि संक्रुद्धः रणे वानरयूथपान् पातयामास बाणौघैः शतशोथसहस्रशः। स मण्डलीकृतधनुः रावणिः समितिञ्जयः हरीन् अभ्यहनत् क्रुद्धः परं लाघवमास्थितः। ते वध्यमाना हरयः नाराचैः भीमविक्रमाः सौमित्रिं शरणं प्राप्ताः प्रजापतिमिव प्रजाः। ततः समरकोपेन ज्वलितो रघुनन्दनः चिच्छेदकार्मुकं तस्य दर्शयन् पाणिलाघवम्।
सोऽन्यत्कार्मुकमादाय सज्जं चक्रे त्वरन्निव तदप्यस्य त्रिभिर्बाणैः लक्ष्मणो निरकृन्तत अथैनं छिन्नधन्वानम् आसीविषविषोपमैः विव्याधोरसि सौमित्रिः रावणिं पञ्चभिः शरैः ते तस्य कायं निर्भिद्य महाकार्मुकनिःसृताः निपेतुर्धरणीं बाणाः रक्ता इव महोरगाः स भिन्नवर्मा रुधिरं वमन् वक्त्रेण रावणिः जग्राह कार्मुकश्रेष्ठं दृढज्यं बलवत्तरम् स लक्ष्मणं समुद्दिश्य परं लाघवमास्थितः ववर्ष शरवर्षाणि वर्षाणीव पुरन्दरः मुक्तम् इन्द्रजिता तत्तो शरवर्षम् अरिन्दमः अवारयदसम्भ्रान्तः लक्ष्मणः सुदुरासदम् दर्शयामास च तदा रावणिं रघुनन्दनः असम्भ्रान्तो महातेजाः तदद्भुतमिवाभवत् ततस्तान् राक्षसान् सर्वान् त्रिभिरेकैकमाहवे अविध्यत् परमक्रुद्धः शीघ्रास्त्रं सम्प्रदर्शयन् राक्षसेन्द्रसुतं चापि बाणौघैः समताडयत् सोऽतिविद्धो बलवता शत्रुणा शत्रुघातिना असक्तं प्रेषयामास लक्ष्मणाय बहून् शरान् तान् प्राप्तान् सितैर्बाणैः चिच्छेद रघुनन्दनः सारथेरस्य चरणे रथिनो रथसत्तमः शिरोजहार धर्मात्मा भल्लेनानतपर्वणा असूतास्ते हयास्तत्र रथम् ऊहुरविक्लबाः मण्डलान्यभिधावन्तः तदद्भुतमिवाभवत् अमर्षवशमापन्नः सौमित्रिः दृढविक्रमः प्रत्यविध्यद्धयांस्तस्य शरैर्वित्रासयन् रणे अमृष्यमाणस्तत्कर्म रावणस्य सुतो बली विव्याध दशभिर्बाणैः सौमित्रिं तम् अमर्षणम् ते तस्य वज्रप्रतिमाः शराः सर्पविषोपमाः विलयं जग्मुराहत्य कवचं काञ्चनप्रभम् अभेद्य कवचं मत्वा लक्ष्मणं रावणात्मजः ललाटे लक्ष्मणं बाणैः सुपुङ्खैः त्रिभिरिन्द्रजित् अविध्यत् परमक्रुद्धः शीघ्रास्त्रं च प्रदर्शयन् तैः पृषत्कैर्ललाटस्थैः शुशुभे रघुनन्दनः रणाग्रे समरश्लाघी त्रिशृङ्ग इव पर्वतः स तथा ह्यर्दितो बाणैः राक्षसेन महामृधे तमाशु प्रतिविव्याध लक्ष्मणः पञ्चभिः शरैः विकृष्येन्द्रजितो युद्धे वदने शुभकुण्डले
लक्ष्मणेन्द्रजितौ वीरौ महाबलशरासनौ अन्योन्यं जघ्नतुर्बाणैः विशिखैः भीमविक्रमौ ततः शोणितदिग्धाङ्गौ लक्ष्मणेन्द्रजितावुभौ रणे तौ रेजतुर्वीरौ पुष्पिताविव किंशुकौ तौ परस्परमभ्येत्य सर्वगात्रेषु धन्विनौ घोरैर्विव्यधतु बाणैः कृतभावावुभौ जये ततः समरकोपेन संयुक्तो रावणात्मजः विभीषणं त्रिभिः बाणैः विव्याध वदने शुभे अयोमुखैः त्रिभिर्विद्ध्वा राक्षसेन्द्रं विभीषणं एकैकेनाभिविव्याध तान् सर्वान् हर्यूथपान् तस्मै दृढतरं क्रुद्धः जघानगदया हयान् विभीषणो महातेजाः रावणेः सुदुरात्मनः सहताश्वादवप्लुत्य रथान्निहतसारथेः रथशक्तिं महातेजाः पितृव्यायमुमोचः तामापतन्तीं सम्प्रेक्ष्य सुमित्रानन्दवर्धनः चिच्छेदनिशितैर्बाणैः दशधा सापतद्भुवि तस्मै दृढधनुः क्रुद्धः हताश्वाय विभीषणः वज्रस्पर्शसमान् पञ्च ससर्जोरसि मार्गणान् ते तस्य कायं निर्भिद्य रुक्मपुङ्खानिमित्तगाः बभूवुर्लोहिता दिग्धाः रक्ता इव महोरगाः स पितृव्याय संक्रुद्धः इन्द्रजिच्छरमाददे उत्तमं रक्षसां मध्ये यमदत्तं महाबलः तं समीक्ष्य महातेजाः महेशुं तेन संहितं लक्ष्मणोऽप्याददे बाणम् अन्यं भीमपराक्रमः कुबेरेण स्वयं स्वप्ने स्वस्मै दत्तं महात्मना दुर्जयं दुर्विषह्यं च सेन्द्रैरपि सुरासुरैः तयोस्ते धनुषी श्रेष्ठे बाहुभिः परिघोपमैः विकृष्यमाणे बलवत् क्रौञ्चाविव चुकूजतुः ताभ्यां तौ धनुषि श्रेष्ठे संहितौ सायकोत्तमौ विकृष्यमाणौ वीराभ्यां भृशं जज्वलतुः श्रिया तौ भासयन्तावाकाशं धनुर्भ्यां विशिखौच्युतौ मुखेन मुखमाहत्य सन्निपेततुरोजसा सन्निपातस्तयोश्चासीत् शरयोर्घोररूपयोः सधूमविस्फुलिङ्गश्च तज्जोऽग्निर्दारुणोऽभवत् तौ महाग्रहसङ्काशौ अन्योन्यं सन्निपत्य च सङ्ग्रामे शतधायान्तौ
मेदिन्यां विनिपेततुः शरौ प्रतिहतौ दृष्ट्वा तावुभौ रणमूर्धनि व्रीळितौ जातरोषौ च लक्ष्मणेन्द्रजितौ तदा सुसंरब्धस्तु सौमित्रिः अस्त्रं वारुणमाददे रौद्रं महेन्द्रजिद्युद्धे व्यसृजद्युधि निष्ठितः तेन तद्विहतं त्वस्त्रं वारुणं परमाद्भुतं ततः क्रुद्धो महातेजाः इन्द्रजित् समितिञ्जयः आग्नेयं सन्दधे दीप्तं सलोकं संक्षिपन्निव सौरेणास्त्रेण तद्वीरः लक्ष्मणः प्रत्यवारयत् अस्त्रं निवारितं दृष्ट्वा रावणिः क्रोधमूर्च्छितः आसुरं शत्रुनाशाय घोरम् अस्त्रं समाददे तस्माच्चापाद्विनिष्पेतुः भास्वराः कूटमुद्गराः शूलानि च भुसुण्ड्यश्च गदाः खड्गाः परश्वथाः तद्दृष्ट्वा लक्ष्मणः संख्ये घोरमस्त्रमधासुरम् अवार्यं सर्वभूतानां सर्वशत्रुविनाशनम् माहेश्वरेण द्युतिमान् तदस्त्रं प्रत्यवारयत् तयोः सुतुमुलं युद्धं सम्बभूवाद्भुतोपमं गगनस्थानि भूतानि लक्ष्मणं पर्यवारयन् भैरवाभिरुते भीमे युद्धे वानररक्षसां भूतैर्बहुभिराकाशं विस्मितैरावृतं बभौ ऋषयः पितरो देवाः गन्धर्वा गरुडोरगाः शतक्रतुं पुरस्कृत्य ररक्षुर्लक्ष्मणं रणे अथान्यं मार्गणश्रेष्ठं सन्दधे राघवानुजः हुताशनसमस्पर्शं रावणात्मजदारणम् सुपत्रम् अनुवृत्ताङ्गं सुपर्वाणं सुसंस्थितं सुवर्णविकृतं वीरः शरीरान्तकरं शरम् दुरावारं दुर्विषह्यं राक्षसानां भयावहम् आसीविषविषप्रख्यं देवसङ्घैः समर्चितम् येन शक्रो महातेजाः दानवान् अजयत्प्रभुः पुरा दैवासुरे युद्धे वीर्यवान् हरिवाहनः तदैन्द्रमस्त्रं सौमित्रिः संयुगेष्वपराजितं शरश्रेष्ठं धनुश्रेष्ठे नरश्रेष्ठोऽभिसन्दधे सन्धायामित्रदलनं विचकर्षशरासनं सज्यम् आयम्य दुर्धर्षं कालो लोकक्षये यथा सन्धाय धनुषि श्रेष्ठे विकर्षन्निदमब्रवीत् लक्ष्मीवान् लक्ष्मणो वाक्यम् अर्थसाधकमात्मनः
धर्मात्मा सत्यसन्धश्च रामो दाशरथिः यदि पौरुषे चाप्रतिद्वन्द्वः शरैनं जहि रावणिम् इत्युक्त्वा बाणमाकर्णं विकृष्य तमजिह्मगम् लक्ष्मणः समरे वीरः ससर्जेन्द्रजितं प्रति ऐन्द्रास्त्रेण समायोज्य लक्ष्मणः परवीरः सशिरः सशिरस्त्राणं श्रीमज्ज्वलितकुण्डलं प्रमथ्येन्द्रजितः कायात् पातयामास भूतले तद्राक्षसतनूजस्य छिन्नस्कन्धं शिरो महत् तपनीयनिभं भूमौ ददृशे रुधिरोक्षितम् हतस्तु निपपाताशु धरण्यां रावणात्मजः कवचे सशिरस्त्राणः विध्वस्तः सशरासनः चुक्रुषुस्ते ततः सर्वे वानराः सविभीषणाः हृष्यन्तो निहते तस्मिन् देवावृत्रवधे यथा अथान्तरिक्षे देवानां ऋषीणां च महात्मनाम् अभिजग्ने च सन्नादः गन्धर्वाप्सरसामपि पतितं तमभिज्ञाय राक्षसी सा महाचमूः वध्यमाना दिशो भेजे हरिभिर्जितकाशिभिः वानरैर्वध्यमानास्ते शस्त्राण्युत्सृज्य राक्षसाः लङ्काम् अभिमुखाः सश्रुः नष्टसंज्ञाः प्रधाविताः दुद्रुवुर्बहुधा भीताः राक्षसाः शतशो दिशः त्यक्त्वा प्रहरणान् सर्वे पट्टिसासि परस्वथान् केचिल्लङ्कां परित्रस्ताः प्रविष्टा वानरार्दिताः समुद्रे पतिताः केचित् पर्वतमाश्रिताः हतम् इन्द्रजितं दृष्ट्वा शयानं समरक्षितो राक्षसानां सहस्रेषु न कश्चित् प्रत्यदृश्यत यथास्तङ्गतादित्ये नावतिष्ठन्ति रश्मयः तथा तस्मिन्निपतिते राक्षसास्ते गता दिशः शान्तरश्मिरिवादित्यः निर्वाण इव पावकः स बभूव महातेजाः व्यपास्तगतजीवितः प्रशान्तपीडा बहुलः नष्टारिष्टः प्रतापवान् बभूव लोकः पतिते राक्षसेन्द्रसुते तदा हर्षं च शक्रो भगवान् सह सर्वैः सुरर्षभैः जगामनिहते तस्मिन् राक्षसे पापकर्मणि आकाशे चापि देवानां शुश्रुवे दुन्दुभिस्वनः नृत्यद्भिः अप्सरोभिश्च गन्धर्वैश्च महात्मभिः ववृषुः पुष्पवर्षाणि तदद्भुतमभूत्
तदा प्रशशंसुर्हते तस्मिन् राक्षसे क्रूरकर्मणि शुद्धा आपो दिशश्चैव जहृषुर्दैत्यदानवाः आजग्मुः पतिते तस्मिन् सर्वलोकभयावहे ऊचुश्च सहिताः सर्वे देवगन्धर्वदानवाः विज्वराः शान्तकलुषाः ब्राह्मणा विचरन्त्विति ततोऽभ्यनन्दन् संहृष्टाः समरे हरियूथपाः तमप्रतिबलं दृष्ट्वा हतं नैरृतपुङ्गवम् विभीषणो हनूमांश्च जाम्बवांश्चर्षयूथपः विजयेनाभिनन्दन्तः तुष्टुवुश्चापि लक्ष्मणम् क्ष्वेळन्तश्च नदन्तश्च गर्जन्तश्च प्लवङ्गमाः लब्धलक्षा रघुसुतं परिवार्योपतस्थिरे लाङ्गूलानि प्रविध्यन्तः स्फोटयन्तश्च वानराः लक्ष्मणो जयतीत्येवं वाक्यं विश्रावयंस्तदा अन्योन्यं च समाश्लिष्य कपयो हृष्टमानसाः चक्रुरुच्चावचगुणाः राघवाश्रयजाः कथाः तदसुकरमथाभिवीक्ष्य हृष्टाः प्रियसुहृदो युधि लक्ष्मणस्य कर्म परममुपलभन् मनः प्रहर्षम् विनिहतमिन्द्ररिपुं निशम्य देवाः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 91तमः सर्गः।